குடும்பத்தில் எல்லாரோடைய நாமதேய நட்சத்திரம் மனசுல ஒரு வாட்டி சங்கல்பத்தை பண்ணுங்கோ. சங்கல்ப விதானம் தெரிஞ்சவா சங்கல்பத்தை பண்ணுங்கோ. தெரியாதவா தாயாரையும் பெருமாளையும் பிரார்த்தனை பண்ணுங்கோ. சர்வேஷாம் பக்தஜனானாம் க்ஷேமஸ்தைரிய விஜய வீரிய அபய ஆயுராரோக்கிய ஐஸ்வர்ய அபிவிருத்தியர்த்தம் தர்மார்த்த காம்யமோக்ஷ சதுர்வித பலபுருஷார்த்த சித்தியர்த்தம் மனோவாஞ்சதா பலசித்தியர்த்தம் ராஜத்வாரே சர்வகாரிய அனுகூலதா சித்தியர்த்தம் ஆரோக்கிய திருடகாத்திர வஜ்ரசரீராபிவிருத்தியர்த்தம் லோகக்ஷேமார்த்தம் ஸ்ரீ பத்மாவதி ஸ்ரீனிவாச கிருபாகடாட்ச சித்தியர்த்தம் கல்யாண மகோத்சவம் ஆச்சார்ய முகேன அத்ய கரிஷ்யே சர்வம் ஸ்ரீ வெங்கடேஷார்ப்பணமஸ்து. கோவிந்தா.
वार्तिषि अग्ने विदतमन्तरा ब्रह्मदेन पुनीमहे उभाभ्यां देवसवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्यागात् यस्यै बह्वे स्तनुवो वेदपृष्ठाः तया मदन्तसधमाद्येषो वयज्ञस्यामपदयोरयीणां वैश्वानरो रश्मिभिर्मा पुनातो वातप्राणेन शिरोमयो भोः या वा पृथिवी पयसा पयोभिः दावरी यज्ञे मा पुनीतां बृहद्भिः सवितस्त्रिभिः परिशिष्टैर्देवमन्मभिः अग्ने दक्षैः पुनाहिमा येन देवा अपुनता येनापो दिव्यङ्गसः येन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषिभिः संभृतकं रसं सर्वकं सपोतमस्नाति सदिदं मातरिश्वना पावमानीर्य अध्येति ऋषिभिः संभृतकं रसं तस्मै सरस्वती दुहे क्षीरकं सर्पिर्मधोदकं पावमाने स्वस्त्ययनेः सुदुघाहि वयस्वतीः ऋभिः संभृतो रसः ब्राह्मणे स्वमृतकं हितं पावमानेर्दिशन्तु नः इमं लोकमसोमं कामान् समर्थयन्तु नः देवी देवैः समाभृताः पावमाने स्वस्त्ययनेः सुदुघाहि घटश्च्युतः ऋभिः संभृतो रसः ब्राह्मणे स्वमृतकं हितं येन देवा पवित्रेण आत्मानं पुनते सदा येन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रं सतोद्यामकं हिरण्मयं येन ब्रह्मविदो वयं ओदं ब्रह्म पुनीमहे इन्द्रस्वनीते सहमा पुनातो सोमस्वस्त्या वरुणस्वमीक्ष्या यमो राजा ब्रह्मणाभिः पुनातु मा यादवेदामोर्जयन्त्या पुनातो भवत्भुवस्सुवः तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं सन्नो अस्तद्विपदे सञ्चतुष्पदे ॐ शान्तिः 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 तीव्रान्तीव्रेणामृतेन मधुमतिं मधुमता सजामसग्सोमेन सोमोशस्यभ्यां पच्चसरस्वत्ते पच्चस्वेन्द्राय सूत्रां पच्चस्व परितोषिं ददातु तग्गसोमोजवुत्तमग्हविः अधन्वायो नर्यो अप्सन्तराजुषावसोममन्त्रेभिः वायो पूतपवित्रेण प्रां सोमो अजधृतः इन्द्रश्च यज्ञसखा वायो पूतपवित्रेण प्रत्यं सोमो अजधृतः इन्द्रश्च यज्ञसखा पुनाते देवरेश्वतङ्गसोमङ्गसूर्यजदुहिता वारेण तस्वतना
ब्रह्मक्षत्रं पावते तेजायन्द्रयज्ञदुराज सोमसुतासुतोमदाय शुक्रेण देवदेवता प्रवर्धिरसेनान्नं यजमानाय देहि सुविधं गजवमन्दो जवं सिद्धदादान्त्यनपूर्वं वियोज इह येषां गुणखिवोजानान् एव रकिषो नमावुक्तन्न जग्मुः अजामरेहेतशस्यभ्या अन्तरस्वत्ते त्वेन्द्रायत्वा सुत्राम्ने एष तेजो निस्तेजासेत्वा वीर्यायत्वा बलायत्वा नानाहि वा अन्देवहेतग्गसतस्कृतं मासग्गशिक्षातां परमें व्योमन् सुरात्वमदेष्पिणे सोमाये समामाहिर्गसि स्वांयोनिमा विशन्ते अयामरेहेतस्याश्विनं तेजश्चारच्छतं वीर्यमयीन्द्रं बलम् एष तेजो निर्मोदायत्वानन्दायत्वा महादेत्वा तेजो तेजोमये देहि वीर्यामसि वीर्यं मये देहि बलामसि बलं मये देह्योजोमये देहि मन्युराजमन्यं मये देहि सहोजतहो मये देहि या व्याघ्रं विषोजकौभव्रकं च रक्षति शेरं पादतृणङ्गसग्गहग्गसेमं पात्वङ्गहासः यदा पिपेषमातरं पत्रप्रमोदितोधयन् एतत्तदग्ने अरिणो भवाम्यः तौ पितरौ मया सम्पृजत्तु सम्मा भद्रेण भृङ्क्त विपृतस्तविमा पापेन भृङ्क्त देवायज्ञमातन्वत भेषजं भिषजाश्विना वाच सरस्वते भिषगेन्द्रायेन्द्रियाणि ददातः दीक्षायेरोपग्गसर्पाणि प्रायणेयश्चतोक्मानि त्रयश्चारूपग्गसोमज्जलाजासोमाग्गसवो मधु आदित्यरूपं मातरं महावीरस्य नग्नहोः रूपमोपसदामेतस्तिस्रो रात्रे सुरासुत सोमस्य रूपं क्रीतस्य परिषद्वरे सिध्यते अस्यभ्यां दुग्धं भेषजमिन्द्रायेन्द्रग्गसरस्वत्या आसन्दे रूपग्गराजासन्दे वेद्ये कुम्भेतो राधाने अन्तार उत्तरवेद्यारूपं कारोदरोऽभिषगे वेद्या वेदसमाप्यते परगिषा बर्हिरिन्द्रियं रूपेण योपाप्यते प्रणेतो अग्निरग्निना अवर्धनं यदस्विनाग्निध्रं यद्धरद्वते इन्द्रायेन्द्रगदत्कृतं पत्नेतालङ्कारगावत्यः प्रैषभिप्रेषणाप्नोत्याप्रेभिराप्रेर्यज्ञस्य प्रजाजेभिरणजान्वाषट्कारेभिराहुतिः पशुभिः पशूनाप्नोति प्रोलासेरहवेज्ञस्य छन्दोभिच्चामिधेनेर्याज्याभिर्वषट्कारान् धानाङ्कारं वसक्तावपरेवापपयो दधी सोमश्च रूपग्ग अभिषामक्षावाजीनं मधु धानानाङ्गरूपं कुवालं परेवापश्चाको धूमाः शक्तोनाङ्गरूपं वधारमुपवाकाङ्करं पश्च पजातो रूपं युध्यवादध्नो रूपं कर्कन्धोनि सोमश्च रूपं वाजीनङ्गसौम्यस्य रूपमामिक्षा आश्रावयेति स्तोत्र्या प्रत्याश्रावो अनुरूपः यजेति धायारूपं प्राघाताय यजामहाः अर्धरजैरुत्तानाङ्गरूपं पदैराप्नोति निविदाः प्रणवे शस्त्राणाङ्गरूपं पयासा सोमाप्यते अश्रुभ्यां प्रातःसवनमिन्द्रेण इन्द्रं माद्यं दिनं वैश्वदेवग्गदरद्वद्यादतेजामां तग्गसवानं वायव्यैर्वायव्यान्याप्नोति सतेन द्रोणकलशं कुम्भेभ्यां वृणासते तालेभिस्तालेराप्नोति यजर्भिराभ्यन्ते ग्रहैस्तोमाश्च विष्टोतिः छन्दोभिरुत्ता सत्राणि साम्ना आवभृता अभ्यते लाभिर्भक्षाणाप्नोति सोक्तवाकेनाशिषाः यय्युनापत्ने संयाजान्तमिष्टयजुषा दग्धत्तां रतेन दीक्षामाप्नोति दीक्षया अप्नोति दक्षिणां दक्षिणा श्रद्धामाप्नोति श्रद्धया सत्यमाप्यते एतावद्रूपं यज्ञस्य यद्देवे ब्रह्मणागतं तदेतत्सर्वमाप्नोति यज्ञेषु उत्त्रापणे सुते
पुरावन्तं परगिषदग् सुवीरं यज्ञज्ञ हिन्वन्त्यमघिषा नमोभिः तदा नाः सोमं दिवि देवता सुमदेवेन्द्रं यजमानाः स्वर्गाः यश्च रथः सम्भृतवोषधेटतोमध्यतट्पद्वराजासुतस्य ते राजन्वयजमानं मदेन सरस्वदेवच्युरायन्द्रामग्निं यमच्युरा नमो चेरासुरातसरस्वतो राजेन्द्रयाय इमं दग्गक्रं मधो मन्दमिन्दग्गतो मङ्गराजानमिह भक्षयामि यतत्रारिप्तग्गरचरसुतत्र यदन्ध्रो अपे पश्चेभिः अहं तदच्चमनादजुवेरतो मग्गराजानमिह भक्षयामि पितृभ्यः स्वधायभ्यः स्वधा नमः पितामहेभ्यः स्वधायभ्यः स्वधा नमः प्रपीतामहेभ्यः स्वधायभ्यः स्वधा नमः अक्षन् पितरो मे वदन्त पितरो ते दृपन्त पितराः पितारस्सुन्दध्वाम् पुनन्तो मा पितरस्सोम्यादः पुनन्तो मा पितामहः पुनन्तो प्रपीतामहाः पवित्ररसतायुषा पुनन्तो मा पितामहः पुनन्तो प्रपीतामहाः पवित्ररसतायुषा विश्वमाजुर्विष्णवै अग्नायोगोडभवदादवोर्जमिषं जनः आरेभादस्वदच्छुनाम् पुनन्तो मा देवजना पुनन्तो मनादधियाः पुनन्तो विद्वाभूतान जाता वेद पुनेः मा पवित्रेण पुनेः मा शुक्रेण देवदेद्यात् आग्नेः गत्वा गतो गरणो यत्ते पवित्रमर्चिष्यग्ने विदातवन्तर ब्रह्मतेन पुनातु मा भवामानश्चोद्यन पवित्रेण विचरेषुणिः जप्पोधा सपूनातु मा भाभ्यां देवतविदः पवित्रेण च मां पूर्णिः विश्वदाः वैश्वदेवी पूर्णति देव्यागाद्यज्जामिमा भगवत्तन्वो वीतवृष्टाः तया मदन्ततमादेवयज्ञामुपताजोरयीनाम् येषामानात्समानतः पितरो यमराज्य तेषाल्लोकस्वधारमो यज्ञो देवेषु कल्पताम् येषामानात्समानतो जीवा देवेषु मामकाः तेषाग्रश्रीर्मये कल्पतामस्मिन् लोके शतग्रसमाः द्वे श्रुति आषडवं पितॄणामहं देवानामुतमध्यानाम् ताभ्यामिदं विश्वमेधस्वमेधयदन्तरा पितरं मातरं च इदग्ग हविप्रजनानं मे तथा वीरग्ग सर्वागणग्ग स्वदय आत्मधने प्रजाधने पशने लोकधन्यापजधने अग्निप्रजां बाहुलां मे करोद्वन्नं पयोरेतो आत्मासु दत्ता धीरतामवार उत्तरासमुन्मध्यमा पितरः सौम्यासाः असौम्यराविकारे तज्ञास्तेन वन्त पितरो हवेषु तद्घोषो प्रत्येकितो वनेषात्वग्गरजिष्टमनुषि पन्थाम् तव प्रणीते पितरो न जिन्दो देवेषु तत्रामपजन्त धीराः प्रजायिन पितरस्तोमपूर्वे कर्माणि चक्रपावमानधीराः वन्वन्नवादपरिधीर्गरपोर्णवीरेभिरश्चैर्मघवा भवानः तद्गोषो पितृपित्संविधानो नुद्याभा पृथिवी आतातन्ताम् तस्मै दयन्त अभिजा विदेमवयग्गज्जामुपताजोरयीनाम् बर्हेणतः पितरवोत्यर्वागिमावो अव्याजागमाजुषध्वम् तागतावाधासन्तामेणाता नः संयोरारपोददत उपाहूता पितरः सौम्यासो बर्हिष्येष्णदशप्रियेषु तागमन्तते कश्रो मन्तते भ्रुवन्तते एवं तस्मान् आहं पितृंसो वितत्रा अविच्युनपादञ्च विक्रमाणञ्च विष्णोः वर्गिषतो ये सुतया तुदश्च भजन्त वित्तैगागामिष्टाः अग्निष्वात्ता पितरयेह गच्छत सतः सतः सतत सुप्रणेतयः अत्ता अवेयज्ञप्रयातान परिगिष्यता आरयज्ञ सर्वा वीरं ददातन आयन्तन पितरः सौम्यासो अग्निष्वात्ता पतिभिर्देवजानैः अस्मिन्यज्ञे तदयामदन्तो भ्रुवन्तो ते एवं तस्मान् ये अग्निष्वात्ता ये अनग्निष्वात्ता मध्ये दिवस्वतया मादयन्ते तेभ्यः स्वरालजोलेति मेतां यातावसं जन्मन् तर्पयाति अग्निष्वात्तान् तमतो अवामहे नाराशग्गते सोमपीतं य आसुः तेन विप्रादस्य कवा भवन्तवयग्गज्जामुपताजोरयीनाम् आज्याजानो दक्षिणतो निषद्येवं यज्ञमभिक्रीणेत विश्वे माहिद्गजट्टपतरक्केनाजन्नो यद्वागपुरुषतकराम
आसीनादो अरुणेन उपस्थे रजन्तत्तदाजुषे मत्याय पुत्रेभ्यपितरत्तवत्स प्रयच्च ततयोर्जं ददात यमग्ने कव्यवाहनत्तं षण्मन्यादे रजम् अन्नाघेर्भिः श्रवाय्यं देवत्रापाणयायुजम् यो अग्निकौ व्यवाहनपितॄन्यक्षादितावुदाः वेदो हव्यानि वोजति देवेभ्यश्च पितृभ्यः त्वमग्नेळितो जातवेदो बाढव्यारे सुरभीने गत्वे राधा पितृभ्यस्तुधयाते क्षण्णद्युत्तं देव प्रयाता अभिज्ञासि इदं पितृभ्यो नमोऽस्तज्जय पूर्वादोज उपाराधयोः ये पार्थे वेदधश्चा श्रद्धा एव आनूनग्गसु वृजनादिविक्ष ये चेह पितरो ये च नेहयागच्च विद्मया ऊजनप्रा विद्मा संवेत्तैति ते जातवेदस्तुधाभिर्यज्ञग्गसुकृतं जुषस्व अथा यथा आनपितरपरासप्रत्रादो अग्नरतमाजुषाणाः सुचेतायन्ते देदवन्तदा दक्षामाभिन्दन्तो रणिरपौव्रन् उषन्तत्वानते एवं कृषन्तत्वमे धीमहि उषन्नो सतावाह पितॄन्नभिषेर्तावे अपाम्पेन नमो चराजेन्द्रोदावर्तयः विश्वायजायस्मृताः सोमो राजामतग्गसतरेजेषेणाजगान्मृत्यं ततेरा सत्यमन्त्रियं विपानग्गशुक्रमन्दादयन्द्रश्चेन्द्रियमिदं पयोमृतं मधु अद्भक्षीरं व्यापत्कृङ्गाङ्गरतो धिया ततेरा सत्यमिन्द्रियं विपानग्गशुक्रमन्दादयन्द्रश्चेन्द्रियमिदं पयोमृतं मधु होमामध्यो व्यापच्छन्दताग्गषट्दुषत् ततेरा सत्यमिन्द्रियं विपानग्गशुक्रमन्दादयन्द्रश्चेन्द्रियमिदं पयोमृतं मधु अन्नात्मसो सम्ब्रह्माणाव्यापक्षत्रं पयत्सोमं प्रजापाति ततेना सत्यमिन्द्रियं विपानग्गशुक्रमन्दादयन्द्रश्चेन्द्रियमिदं पयोमृतं मधु रेतोमूत्रं विजाहाति योनिं प्रविशतीन्द्रिय गर्भो जरायुनावृतवुल्बं जगादिजन्माना ततेना सत्यमिन्द्रियं विपानग्गशुक्रमन्दादयन्द्रश्चेन्द्रियमिदं पयोमृतं मधु दृष्ट्वा रूपे व्याकारो सत्यानृते प्रजापातिः अश्रद्धामठते दादा श्रद्धाग्गसत्ये प्रजापातिः ततेना सत्यमिन्द्रियं विपानग्गशुक्रमन्दादयन्द्रश्चेन्द्रियमिदं पयोमृतं मधु वेदेन रूपे व्यापवत्सुता शतो प्रजापातिः ततेना सत्यमिन्द्रियं विपानग्गशुक्रमन्दादयन्द्रश्चेन्द्रियमिदं पयोमृतं मधु दृष्ट्वा पारित्रुतो रथग्गशुक्रेण शुक्रं व्यापिवत्पयत्सोमं प्रजापातिः ततेना सत्यमिन्द्रियं विपानग्गशुक्रमन्दादयन्द्रश्चेन्द्रियमिदं पयोमृतं मधु शीशेन तन्त्रं मनस मनीषिणा ओर्णासोत्रेण कवयो भजन्ति अश्विना यज्ञग्गसावितरस्वतेन्द्रश्च रूपं वरुणोऽभिषज्जन् ततश्च रूपमदग्गदते वित्तिश्रोता दुर्देवता अस्सग्गरराणाः लोमान् तत्पैर्बहुदानदोग्माभित्वगत्यमा भवन्नलाजाः तदश्विना विडजा रुद्रवर्तने सरस्वते वयति वेदो अन्तारम् अस्ते मज्जानं मातरेकारोदरेण ददातो गवान्तुदि सरस्वते मनादा वेदलं वसुरा सत्याभ्यां वयतदरसतं वपुः रथं परिच्युतानरोः इदं नग्नोर्देरस्तदारन्नवेम पयासा शुक्रमतं जनित्रग्गसुराजामूत्राज्जनयन्तरेताः अपामादिन्दुर्मतिं बाधमाना ऊवज्यं वादग्गदभ्यं तदारात् इन्द्रसूत्रामाहृदायेन सत्यं पौरोलासेन सपिता जाना एकक्लोमानं वरुणोऽभिषज्जन्मतस्त्रयवायव्यैर्णमेनादिवित्तम् आन्ध्राणस्तालेर्मधुपिण्डमानापदाः पात्रानुसुदुगानधेनुः तेन च पत्रन्न प्लेहादते विरासन्देनावेरुदरन्न माता कुम्भो वा निष्ठज्जानदासते पर्यस्मिन्नग्रेयोऽन्याङ्गर्भो अन्तः राजर्वक्ततदारवच्चोदहेन कुम्भे स्वदां पितृभ्याः मुखग्गसदस्तिरयुत्सतेन धिक्वा पवित्रामत्युनाथन्तरस्वति शप्पन्नपायुर्पिटगच्चबालो वच्चर्णदेवो अराधरश्वि अश्विभ्यां चक्षुरमतङ्ग्रहाभ्यां चागेन तेजो अभिषासतेन पक्ष्मानि गोधूमैः कुबालेरुतानि पेधो न शुक्रमसीतं वदाते अविर्नमेढो न च वीर्याय प्राणस्य पन्थ अमृतोग्रहाभ्याम् सरस्वत्यपवाकैर्व्यानन्नस्यानि बर्हिर्पदारैर्जजान इन्द्रश्च रूपमृषभो बलाय कर्णाभ्याग्श्रोत्रामृतङ्ग्रहाभ्याम्
यवानपरिगिर्भ्रुविकेसाराणि कर्कन्दो जज्ञे मधुसारकं मुखात् आत्मन्नुपस्तेन विकश्चलोमुखे श्मश्रोणिनव्याघ्रलोमा केशानशीर्षण्यसासे श्रियेशिका आशिग्गाश्चलो मद्विषेरिन्द्रियाणि अङ्गान्यात्मजातदस्वनात्मन्दे समाधा सरस्वती इन्द्रश्चरूपग्गतमानमायच्छन्द्रेण ज्योतिरमुदन्तधानाः सरस्वतीयोऽन्याङ्गर्भामन्तरश्चभ्यां पत्न्यसुकृतं बिपर्ति अपाङ्गरसेन वरो नौनसाम्नेन्द्रज्ञश्रिये जनयन्नप्सु राजा तेजःपशूनाङ्गहविरिन्द्रियावत्परितृतापजातारकं मधु अश्युभ्यां दुग्धं पटजातरस्वत्या सुता सुताभ्यां मदस्सोमयुन्धुः चतुर्होतॄणां चतुर्होतृत्वमिति यदेवैष चतुर्धा होतारः तेन चतुर्होतारः तस्मात् चतुर्होतारोच्यन्ते तच्चतुर्होतॄणां चतुर्होतृत्वं सोमो वै चतुर्होता अग्निः पञ्चहोता धाता षड्होता इन्द्रः सप्तहोता प्रजापतिर्दशहोता एवं चतुर्होतॄणामृद्धिं वेद वृद्धाच्चैव येषामेवं बन्धुतां वेद बन्धुमान् भवति येषामेवं क्लृप्तिं वेद कल्पते स्मै येषामेवमायतनं वेद आयतनवान् भवति येषामेवं प्रतिष्ठां वेद प्रत्येव तिष्ठति ब्रह्मवादिनो वदन्ति दशहोता चतुर्होता पञ्चहोता षड्होता सप्तहोता अथ कस्मात् चतुर्होतारौच्यन्त इति इन्द्रो वै चतुर्होता इन्द्रः खलु वै श्रेष्ठो देवतानामुपदेशनात् एवमिन्द्रज्ञः श्रेष्ठं देवतानामुपदेशनात् वेद वसिष्ठः समानानां भवति तस्मात् श्रेष्ठमायन्तं प्रथमेनैवानुबुध्यन्ते अयमागन्ने अयमवासादिति कीर्तिरस्य पूर्वा गच्छति जनतामायतः अतो येनं प्रथमेनैवानुबुध्यन्ते अयमागन्ने अयमवासादिति दक्षिणां प्रतिग्रहीष्यन् सप्तदशकृत्वोपान्यात् आत्मानमेव समिन्धे तेजसे वीर्याय अथो प्रजापतिरेवैनां भूत्वा प्रतिगृह्णाति आत्मनो नार्चै यद्येनमार्तिज्यात् वृतकं सन्तन्नर्हरेरन् आग्नेध्रे जुहुयात् दशहोतारं चतुर्गृहीतेनाज्येन पुरस्तात् प्रत्यङ्तिष्ठन् प्रतिलोमं विग्राहं प्राणानेवास्योपदासयति यद्येनं पुनरुपशिक्षेयुः आग्नेध्र एव जुहुयात् दशहोतारं चतुर्गृहीतेनाज्येन पश्चात् प्राणासीनः अनुलोममविग्राहं प्राणानेवास्मै कल्पयति प्रायश्चित्तीवाग्भूतेत्यर्तुमुखे जुहोति ऋतूनेवास्मै कल्पयति कल्पन्ते स्मार्तवः क्लुप्ता स्मार्तव आयन्ति षड्ढोता वै भूत्वा प्रजापतिरिदगं सर्वमसृजत समनोसृजत मनसोऽधिगायत्रीमसृजत यद्गायत्रीं यसार्च्छत् कामालभत गायत्र्या अधिछन्दागस्य सृजत
छन्दोभ्योऽधिसाम तत्सामयसार्षदे दालभदा सां नो धियजोगस्य सृजदा यजर्भ्योऽधिविष्णुं तद्विष्णुं यस आर्षदे तमालभता विष्णोरध्योषधीरसृजदा ओषधीभ्योऽधिसोमं तत्सोमं यस आर्षदे तमालभता सोमादधिपशूनसृजदा पशुभ्योऽधीन्द्रं तदिन्द्रं यस आर्षदे तदेनन्नादिप्रावदा इन्द्रैवै सस्वी भवति य एवं वेद नैनं यशोऽधिप्रच्यवते यद्वा इदं किञ्च तत्सर्वमुत्थान एवाङ्गिरसप्रत्यगृह्णात् तदेनं प्रतिगृहीतन्नाहिनत् यत्किञ्च प्रतिगृह्णीयात् तत्सर्वमुत्थानस्त्वाङ्गिरसप्रतिगृह्णात् प्रतिगृह्णीयात् इयं वा उत्थानाङ्गिरसः अनयैवैनत्प्रतिगृह्णाति नैनकं हिनस्ति बर्हिषात् प्रतीयात् गां वा स्वं वा एतद्वै पशूनां प्रियं धाम प्रियेणैवैनं धाम्ना प्रत्येति यो वा अविद्वान् निवर्तयते विशीर्षा सुपाप्मामुस्मिन् लोके भवति अथ यो विद्वान् निवर्तयते सशीर्षा विपाप्मामुस्मिन् लोके भवति देवता वै सप्तपुष्टिकामान्यवर्तयत अग्निश्च पृथिवी च वायुश्चान्तरिक्षं च आदित्यश्च द्यौश्च चन्द्रमाः अग्निन्यवर्तयत सहस्रमपश्यत् पृथिवीन्यवर्तयत सौषधीभिर्वनस्पतिभिरपश्यत् वायुर्न्यवर्तयत समरीचिभिरपश्यत् अन्तरिक्षन्यवर्तयत तद्वयोभिरपश्यत् आदित्योऽन्यवर्तयत स रश्मिभिरपश्यत् द्यौर्न्यवर्तयत सा नक्षत्रैरपश्यत् चन्द्रमान्यवर्तयत सोऽहोरात्रैरर्धमासैर्मासैरऋतुभिः संवत्सरेणापश्यत् तान् पोषान् पश्यति यागस्ते पुष्यन् य एवं विद्वान् च वर्तयते परिच तस्य वा अग्नेर्हिरण्यं प्रतिजग्रहुषः अर्धमिन्द्रियस्यापाक्रामत् तदेतेनैव प्रत्यगृह्णात् तेन वै सोऽर्धमिन्द्रियस्यात्मन्नुपाधत्त अर्धमिन्द्रियस्यात्मन्नुपाधत्ते एवं विद्वान् हिरण्यं प्रतिगृह्णाति अथ यो विद्वान् प्रतिगृह्णाति अर्धमस्येन्द्रियस्यापक्रामति तस्य वै सोमस्य वासप्रतिजग्रहुषः तृतीयमिन्द्रियस्यापाक्रामत् तदेतेनैव प्रत्यगृह्णात् तेन वै स तृतीयमिन्द्रियस्यात्मन्नुपाधत्त तृतीयमिन्द्रियस्यात्मन्नुपाधत्ते एवं विद्वान् वासप्रतिगृह्णाति अथ यो विद्वान् प्रतिगृह्णाति तृतीयमस्येन्द्रियस्यापक्रामति तस्य वै रुद्रस्य गां प्रतिजग्रहुषः चतुर्थमिन्द्रियस्यापाक्रामत् तामेतेनैव प्रत्यगृह्णात् तेन वै स चतुर्थमिन्द्रियस्यात्मन्नुपाधत्त चतुर्थमिन्द्रियस्यात्मन्नुपाधत्ते एवं विद्वान् गां प्रतिगृह्णाति अथ यो विद्वान् प्रतिगृह्णाति चतुर्थमस्येन्द्रियस्यापक्रामति तस्य वै वरुणस्याश्वं प्रतिजग्रहुषः पञ्चममिन्द्रियस्यापाक्रामत् तमेतेनैव प्रत्यगृह्णात् तेन वै स पञ्चममिन्द्रियस्यात्मन्नुपाधत्त पञ्चममिन्द्रियस्यात्मन्नुपाधत्ते एवं विद्वानश्वं प्रतिगृह्णाति अथ यो विद्वान् प्रतिगृह्णाति पञ्चममस्येन्द्रियस्यापक्रामति तस्य वै प्रजापतेः पुरुषं प्रतिजग्रहुषः षष्ठमिन्द्रियस्यापाक्रामत् तमेतेनैव प्रत्यगृह्णात् तेन वै स षष्ठमिन्द्रियस्यात्मन्नुपाधत्त षष्ठमिन्द्रियस्यात्मन्नुपाधत्ते एवं विद्वान् पुरुषं प्रतिगृह्णाति अथ यो विद्वान् प्रतिगृह्णाति षष्ठमस्येन्द्रियस्यापक्रामति तस्य वै मनोस्तल्पं प्रतिजग्रहुषः सप्तममिन्द्रियस्यापाक्रामत् तमेतेनैव प्रत्यगृह्णात् तेन वै स सप्तममिन्द्रियस्यात्मन्नुपाधत्त सप्तममिन्द्रियस्यात्मन्नुपाधत्ते एवं विद्वागस्तल्पं प्रतिगृह्णाति अथ यो विद्वान् प्रतिगृह्णाति सप्तममस्येन्द्रियस्यापक्रामति तस्य वा उत्थानस्याङ्गिरसस्य प्राणप्रतिजग्रहुषः अष्टममिन्द्रियस्यापाक्रामत्
तदेतेनैव प्रत्यगृह्णात् तेन वैसोऽष्टममिन्द्रियस्यात्मन्नुपाधत्ता अष्टममिन्द्रियस्यात्मन्नुपाधत्ते एवं विद्वान् प्राणत्प्रतिगृह्णाति अथ यो विद्वान् प्रतिगृह्णाति अष्टममस्येन्द्रियस्यापक्रामति यद्वा इदं किञ्च तत्सर्वमुत्थान एवाङ्गिरसप्रत्यगृह्णात् तदेनं प्रतिगृहीतन्नाहिनत् यत्किञ्च प्रतिगृह्णीयात् तत्सर्वमुत्थानस्त्वाङ्गिरसप्रतिगृह्णात्वित्येव प्रतिगृह्णीयात् इयं वा उत्थानाङ्गिरसः अनयैवैनत्प्रतिगृह्णाति नैनगं हिनस्ति ब्रह्मवादिनो वदन्ति यद्दशहोदारः सत्रमासदा केन ते गृहपतिनाह्नुवन् केन प्रजा असृजन्तेति प्रजापतिना वै ते गृहपतिनाह्नुवन् केन प्रजा असृजन्त यच्चतुर्होदारः सत्रमासदा केन ते गृहपतिनाह्नुवन् केन औषधीरसृजन्तेति सोमेन वै ते गृहपतिनाह्नुवन् केन औषधीरसृजन्त यत्पञ्चहोदारः सत्रमासदा केन ते गृहपतिनाह्नुवन् केनैभ्यो लोकेभ्यो सुरान् प्राणुदन्त केनैषां पशून् वृञ्जतेति अग्निना वै ते गृहपतिनाह्नुवन् तेनैभ्यो लोकेभ्यो सुरान् प्राणुदन्त तेनैषां पशून् वृञ्जत यत्षड्ढोदारः सत्रमासदा केन ते गृहपतिनाह्नुवन् केनर्तो न कल्पयन्तेति धात्रा वै ते गृहपतिनाह्नुवन् तेनर्तो न कल्पयन्त यत्सप्तहोदारः सत्रमासदा केन ते गृहपतिनाह्नुवन् केन सुवरायन् केनेमान् लोकान् समतन्वन्निति अर्यम्णा वै ते गृहपतिनाह्नुवन् तेन सुवरायन् तेनेमान् लोकान् समतन्वन्निति एते वै देवा गृहपतयः तान् य एवं विद्वान् अप्यन्यस्य गार्हपते दीक्षते भवान्तरमेव सत्रिणा वृह्णोति यो वा अर्यमणं वेद दानकामा अस्मै प्रजा भवन्ति यज्ञो वा अर्यमा आर्यावसतिरिति वै तमाहुर्यं प्रसगं सन्ति आर्यावसतिर्भवति य एवं वेद यद्वा इदं किञ्च तत्सर्वं चतुर्होदारः चतुर्होदृभ्योऽधियज्ञो निर्मितः स य एवं विद्वान् विवदेत अहमेव भूयो वेद चतुर्होत्रेण वेदेति सख्येव भूयो वेद चतुर्होत्रेण वेद यो वै चतुर्होतॄणागुं होतॄन् वेद सर्वासु प्रजास्वन्नमत्ति सर्वादिशोऽभिजयति प्रजापतिर्वैदसहोतॄणागुं होता सोमश्चतुर्होतॄणागुं होता अग्निः पञ्चहोतॄणागुं होता धाता षड्होतॄणागुं होता अर्यमा सप्तहोतॄणागुं होता एते वै चतुर्होतॄणागुं होतारः तान् य एवं वेद सर्वासु प्रजास्वन्नमत्ति सर्वादिशोऽभिजयति प्रजापति प्रजा सृष्ट्वा व्यस्रगं सदा सहृदयं भूतोऽसयत् आत्मनः इत्याह्वयत् आपप्रत्यशृण्वन् ता अग्निहोत्रेणैव यज्ञकर्तनोपपर्यावर्तन्त ताः कुसिन्धमुपवहन् तस्मादग्निहोत्रस्य यज्ञकर्तोः एकऋत्विक् चतुष्कृत्वाह्वयत् अग्निर्वायुरादित्यश्चन्द्रमाः ते प्रत्यशृण्वन् ते दर्शपूर्णमासाभ्यामेव यज्ञकर्तनोपपर्यावर्तन्त तौपौहग्यश्चत्वारि अङ्गानि तस्माद्दर्शपूर्णमासयोर्यज्ञकर्तोः चत्वार ऋत्विजः पञ्चकृत्वाह्वयत् वसवः प्रत्यशृण्वन् ते चातुर्मास्यैरेव यज्ञकर्तनोपपर्यावर्तन्त तौपमहल्लोपच्छवीं मागं समस्यमज्जानम् तस्माच्चातुर्मास्यानां यज्ञकर्तोः पञ्चर्त्विजः षट्कृत्वाह्वयत् ऋतवः प्रत्यशृण्वन् ते वसुबन्धेनैव यज्ञकर्तनोपपर्यावर्तन्त तौपौहंस्तनाभाण्डौ शिष्णमवाञ्चं प्राणं तस्मात् वसुबन्धस्य यज्ञकर्तोः षड्ऋत्विजः सप्तकृत्वाह्वयत् होत्रा प्रत्यशृण्वन् ता सौम्येनैवाध्वरेण यज्ञकर्तनोपपर्यावर्तन्त
तावौहान् सप्तशीर्षण्यान् प्राणान् अस्मात् सौम्यस्याध्वरस्य यज्ञकृतोः सप्तहोत्रा प्राचीर्वषट्कुर्वन्ति असकृत्वोह्वयत् तव प्रत्यशृणोत् तत्कर्मणैव संवत्सरेण सर्वैर्यज्ञकृतभिरुपपर्यावर्तत तत्सर्वमात्मानमपरिवर्गमुपौहत् तस्मात् संवत्सरे सर्वे यज्ञकृतवोऽवरुध्यन्ते तस्मात् दशहोता चतुर्होता पञ्चहोता षड्होता सप्तहोता एकहोत्रे बलिगं हरन्त्यस्मै प्रजाबलिम् ऐनमप्रतिख्यातं गच्छति य एवं वेद श्रेयो वसीय आयत्सम्भूतं भूतं चित्रकेतुप्रभानाभान् सम्भान् ज्योतिष्मागस्तेजस्वानादभग्रस्तपन्नभितपन्ने रोचनो रोचमानः शोभनः शोभमानः कल्याणः శ్రీ వెంకటపతి అలమేలు మంగయును కదిసియున్నారు తమకమున పెండ్లికిని అదే శ్రీ వెంకటపతి అలమేలు మంగయును కదిసియున్నారు తమకమున పెండ్లికిని కట్టరో పై పై దంపతులకు శేషపాలందియరో చేతులకును బాసికములు కట్టరో పై పై దంపతులకు శేషపాలందియరో చేతులకును సూసకాల పేరంటాండ్లు శోభాన పాడరో సూసకాల పేరంటాండ్లు శోభాన పాడరో మోస
చూచేరదే నెరితెర తీయరో నిక్కి నిక్కి చూచేరదే నెరితెర తీయరో ఒక్కటైరి కొంగు ముళ్ళు ఒనరగవేయరో అదే శ్రీ వెంకటపతి అలమేలు మంగయును కదిసి ఉన్నారు తమకమున పెండ్లికిని కంకణదారములను కట్టరో ఇద్దరికిని సుంకుల పెండ్లి పీట కూర్చుండ పెట్టరో కంకణదారములను కట్టరో ఇద్దరికిని సుంకుల పెండ్లి పీట కూర్చుండ పెట్టరో లంకె శ్రీ వెంకటేశ్వర నీలో మంగను లంకె శ్రీ వెంకటేశ్వర నీలో మంగను దీవించి అంకెల పాన్పు మీద అమరించరో అదే శ్రీ వెంకటపతి అలమేలు మంగయును కదిసియున్నారు తమకమున పెండ్లికిని అదే శ్రీ వెంకటపతి అలమేలు మంగయును కదిసియున్నారు తమకమున పెండ్లికిని
मायमन्नमस्मिति सोऽबिभेत् सर्वं वै मायं प्रधक्षतीति स एतागश्चतुर्होदॄणात्मस्मरणानवस्यत् तानजुहोत् तैर्वै स आत्मानमस्पृणोत् यदग्निहोत्रं जुहोति एकहोदारमेव तद्यज्ञकृतमा आप्नोत्यग्निहोत्रं सिन्धं चात्मनः स्पृणोति आदित्यस्य च सायुज्यं गच्छति चतुरुन्नयति चतुर्होदारमेव तद्यज्ञकृतमा आप्नोति दर्शपूर्णमासौ चत्वारि चात्मनोऽङ्गानि स्पृणोति आदित्यस्य च सायुज्यं गच्छति चतुरुन्नयति समित्पञ्चमी पञ्चहोदारमेव तद्यज्ञकृतमा आप्नोति चातुर्मास्यानि लोमछविं मागं समस्थिमज्जानं तानि चात्मनः स्पृणोति आदित्यस्य च सायुज्यं गच्छति चतुरुन्नयति विर्जुहोति षड्ढोदारमेव तद्यज्ञकृतमा आप्नोति पशुबन्धं स्तनाभाण्डौ शिष्णमवाञ्चं प्राणं तानि चात्मनः स्पृणोति आदित्यस्य च सायुज्यं गच्छति चतुरुन्नयति विर्जुहोति समित्सप्तमी सप्तहोदारमेव तद्यज्ञकृतमा आप्नोति सौम्यमध्वरं सप्तचात्मनः शीर्षण्यान् प्राणान् स्पृणोति आदित्यस्य च सायुज्यं गच्छति चतुरुन्नयति द्विर्जुहोति द्विर्निमा आष्टि विप्राश्नाति दशहोदारमेव तद्यज्ञकृतमा आप्नोति संवत्सरं सर्वं चात्मानमपरिवर्गः स्पृणोति आदित्यस्य च सायुज्यं गच्छति पूर्णाहुतिमुत्तमां जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुप्रचोदयात् स्वाहा महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा వెలయుని కళ్యాణ వేదిగా వెలయుని కళ్యాణ వేదిగా మతి నుండి కలికి జౌవన పుయాగము చేసినతడు వెలయుని కళ్యాణ వేదిగా మతి నుండి కలికి జౌవన పుయాగము చేసినతడు వెలయుని కళ్యాణ వేదిగా మతి నుండి కలికి జౌవన పుయాగము చేసినతడు మలయుని నాభి హోమపు గుండమునను నెలకొన్న విరహాగ్ని నిండాబోసి మలయుని నాభి హోమపు గుండమునను నెలకొన్న విరహాగ్ని నిండాబోసి పొలయుని నిట్టూరు పొల విసరుచును పొలయుని నిట్టూరు పుల విసరుచును ఒలుకు చెమటల నాహుతి ఓసినతడు పొలయుని నిట్టూరు పొల విసరుచును ఒలుకు చెమటల నాహుతి ఓసినతడు వెలయుని కళ్యాణ
ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ